भो जिष्णु, किं करोति भवान्? अहम् आपणं गतवान्। माता तैलम् आनेतुम् उक्तवती। भवान् किं करोति? अहं गृहकार्यं कुर्वन् अस्मि। भवान् समापितवान् वा? न, गणितस्य समापितवान्। विज्ञानस्य इतोपि अस्ति। तद् बहु अस्ति। आम्, सत्यम्। क्रीडितुं समय एव नास्ति। भवान् परियोजना कृतवान् वा? परियोजना तु अहं विस्मृतवान् एव। इतोपि आरम्भं करणीयम्। मम पितुः साहाय्यं स्वीकरोमि। कोऽपि अस्माकं बालानां कष्टं न जानन्ति एव। प्रत्येकः शिक्षकः चिन्तयति केवल तस्य एकमेव विषयम् अस्ति पठितुम् इति। सत्यं, बहु गृहकार्यं भवति। परियोजनमपि अस्ति। अपि च कदाचित् ज्येष्ठानां साहाय्यमपि करणीयम्। कः वदति बालानां जीवनं सुलभम् इति? अस्तु अस्तु, मम माता आह्वयति। श्वः उद्यानवने मिलामः। सम्भाषणं कुर्वः। अस्तु, मिलामः। राम राम। राम राम।